इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् भारतमद्य चलच्चित्र निर्माणस्य डिजिटल सामग्र्याः च क्षेत्रे वैश्विक केन्द्रमस्ति। मुम्बय्यां जियो वर्ल्ड कन्वेन्शन सेन्टर इत्यत्र वेव्स इति प्रथमं वैश्विक मनोरञ्जन सम्मेलनस्य उद्घाटनम् अद्य प्रधानमन्त्रिणा विहितम्। प्रधानमन्त्रिणा प्रोक्तं यत् वेव्स इति शब्देन संस्कृति रचनात्मकता सार्वभौमिक सम्पर्काणां तरङ्गः द्योतते। भारतस्य जीएसटी इति वस्तुसेवाकर संग्रहः अप्रैल मासे 2.37 लक्षकोटिरूप्यकाणां सार्वकालिकम् उच्चस्तरं प्राप्नोत्। पाकिस्तानेन जम्मूकश्मीरे नियन्त्रणरेखोपरि रात्रौ अकारणमेव गोलिकावर्षणं विधाय अनवरतं सप्तमवारं संघर्षविरामस्योल्लङ्घनं कृतम्। अपि च आईपीएल क्रिकेट क्रीडाद्वन्द्वे अद्य सायं जयपुरस्य सवाई मानसिंह क्रिकेट क्रीडाङ्गणे राजस्थान रॉयल्स दलं मुम्बई इंडियन्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अकथयत् यत् भारतमद्य चलच्चित्र निर्माणस्य डिजिटल सामग्र्याः गेमिंग फैशन इत्यनयोः संगीतस्य सजीव प्रसारणस्य च क्षेत्रे वैश्विक केन्द्रस्य रूपेण विकसति। ध्यानास्पदं वर्तते यत् अद्य मुम्बय्यां जियो वर्ल्ड कन्वेन्शन सेन्टर इत्यत्र वेव्स इति प्रथमं वैश्विक मनोरञ्जन सम्मेलनं समुद्घाट्य प्रधानमन्त्रिणा मोदिना एतत् प्रख्यापितम्। तेन प्रोक्तं यत् वेव्स इति शब्देन संस्कृति रचनात्मकता सार्वभौमिक सम्पर्काणां तरङ्गः द्योतते। सः प्रोक्तवान् यत् अनेन वैश्विक मञ्चेन कलाकाराणां रचनाकाराणां च विचाराः वृद्धिमधिगमिष्यन्ते। प्रधानमन्त्री पुनः अकथयत् यत् वेव्स इति वैश्विक ध्यानं समाकर्षयति, यतो हि शताधिकानां देशानां कलाकाराः नवोन्मेषकाः निवेशकाः नीतिनिर्मातारश्च अस्मिन् सम्मेलने एकत्रीभूताः सन्ति। वेव्स इत्यस्य प्रशंसा कुर्वता प्रधानमन्त्रिणा प्रोक्तं यत् अनेन नवोन्मेषकाः रचनाकाराः च प्रोत्साहिताः भविष्यन्ति। वेव्स ये सिर्फ एक्रोनिम नहीं है, ये वाकई एक वेव है। कल्चर की, क्रिएटिविटी की, यूनिवर्सल कनेक्ट की। वेव एक ऐसा ग्लोबल प्लेटफॉर्म है जहां हर कलाकार, हर युवा एक नए आइडिया के साथ क्रिएटिव वर्ल्ड के साथ जुड़ेगा। प्रधानमन्त्री अकथयत् यत् वेव्स शिखर सम्मेलनं वैश्विक मञ्चे भारतस्य रचनात्मक शक्तीनां प्रदर्शनं करोति। तेन प्रतिपादितं यत् वर्तमान समये एनिमेशन इत्यस्य वैश्विकापण मूल्यं $30,400 बिलियन मिततोऽपि अधिकमस्ति। अपि च आगामि दशके अस्य द्विगुणीभूतस्य अनुमानमपि अस्ति। सः प्रोक्तवान् यत् अनेन भारतस्य एनिमेशन ग्राफिक डिजाइन इत्यनयोः उद्योगाय एकः महत्वपूर्णः अवसरः प्रदास्यते। आज भारत फिल्म प्रोडक्शन, डिजिटल कंटेंट, गेमिंग, फैशन और म्यूजिक का ग्लोबल हब बन रहा है। लाइव कंसर्ट से जुड़ी इंडस्ट्री के लिए अनेक संभावनाएं हमारे सामने हैं। आज ग्लोबल एनिमेशन मार्केट का साइज $430 बिलियन से ज्यादा का है। श्री मोदी अकथयत् यत् देशः तृतीया बृहत्तमार्थव्यवस्था भवितुं सकारात्मक दिशि प्रयासं करोति। अपि च अस्य पार्श्वे विश्वस्य तृतीयं बृहत्तमं स्टार्टअप इति पारिस्थितिकी तन्त्रमस्ति। सः प्रोक्तवान् यत् विकसित भारतं प्रति भारतस्य यात्रा अधुनैव समारब्धा अस्ति। सहैव अर्बुदतोऽप्यधिकायाः जनसङ्ख्यायाः देशः भारतम् अर्बुदतोऽप्यधिकानां कथानां देशः अपि अस्ति। भारतस्य जीएसटी इति वस्तुसेवाकर संग्रहः विगतवर्षस्य तुलनायाम् अस्य वर्षस्य अप्रैल मासे 12.6% समेध्य 2.37 लक्षकोटिरूप्यकाणां सार्वकालिकम् उच्चस्तरं प्राप्नोत्। प्राशासनिक सांख्यिक्याः अनुसारम् अप्रैल मासस्य केन्द्रीय वस्तुसेवाकर संग्रहः 34,600,840 सहस्रकोटिरूप्यकाणां, सहैव राज्यवस्तुसेवाकर संग्रहः च 2,70,349 लक्षकोटिरूप्यकाणाम् आसीत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.news.on
newsonair.gov.in इत्यत्र अथ newsonair चलदूरभाष्यतन्त्रांशे अपि समुपलब्धो भविष्यति। पाकिस्तानेन जम्मूकश्मीरे नियन्त्रणरेखोपरि रात्रौ अकारणमेव गोलिकावर्षणं विधाय अनवरतं सप्तमवारं संघर्षविरामस्योल्लङ्घनं विहितम्। रक्षासूत्रैः विज्ञापितं यत् भारतीयसेनया पाकिस्तानीसेनायाः प्रहारस्य प्रभाविप्रकारेण प्रत्युत्तरं प्रदत्तम्। पाकिस्तानीसेनया कुपवाड़ा उरी अखनूर क्षेत्रेषु नियन्त्रणरेखायां गोलिकाप्रहारो विहितः। अत्रान्तरे भारतीयसेनयापि नियन्त्रणरेखायां प्रहारस्य यथोचितमुत्तरं प्रदत्तम्। पहलगामक्षेत्रे आतङ्कप्रकरणमुद्दिश्य भारतेन पाकिस्तानस्य वायुवाहिनीनां कृते स्वकीयः वायुमार्गः पिहितः। क्षेत्रस्य निरुद्धीकरणं मई मासस्य 23 दिनाङ्कं यावत् भविष्यति। नागरिकोड्डयनमन्त्रालयेन संसूचितं यत् अत्रावसे भारतीयाकाशमार्गः पाकिस्तानदेशे पञ्जीकृतविमानानां पाकवायुवाहिनीनां पाकसैन्यविमानानां कृते नोपलप्स्यते। सूचना प्रसारणमन्त्री अश्विनी वैष्णवः प्रोक्तवान् यत् वेव्स शिखरसम्मेलनात् नूतनार्थिकावसराः उत्पत्स्यन्ते। अद्य मुम्बय्याः जियो वर्ल्ड कन्वेन्शन सेंटर इत्यत्र 25,200तमस्य वेव्स इत्यस्य उद्घाटनसत्रं सम्बोधयन् श्रीवैष्णवः अकथयत् यत् शिखरसम्मेलनमिदं निर्मातृभ्यः वैश्विकमञ्चं प्रदास्यति। सहैव ते नूतनप्रविधिना सहापि परिचिताः भविष्यन्ति। मन्त्रिणा कथितं यत् अयं पदक्षेपः निर्मातॄन् विश्वस्य क्रेतृभिः निवेशकैश्च सह संयोजयिष्यति। अत्रावसरे महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः प्रख्यापितवान् यत् भारतं सञ्चारमाध्यमक्षेत्रे मनोरञ्जनक्षेत्रे च विश्वस्य नेतृत्वं विधातुं सज्जमस्ति। तेनोदीरितं यत् मनोरञ्जनार्थव्यवस्था भारतमहाराष्ट्रयोः कृते नूतनविकासस्य आधारभूता अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः ह्यः अमेरिकायाः सचिवेन मार्को रूबियो इत्यनेन सह वार्ताम् अकरोत्। जयशंकरः प्रोदीरितवान् यत् ह्यः जातायाः वार्तायाः अवधौ तयोः मध्ये पहलगामे सञ्जातम् आतङ्क्याक्रमणम् अधिकृत्य चर्चा जाता। श्री जयशंकरः आतङ्क्यपराधिनः आतङ्कसमर्थकान् प्रयोजकान् च विरुध्य न्यायिककार्याचरणं विधातुं समाह्वानम् अकरोत्। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः प्रोक्तवान् यत् जातिजनगणनायाः निर्णयः सामाजिकन्यायं प्रति एनडीए सर्वकारस्य प्रतिबद्धतां प्रदर्शयति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् श्रीप्रधानः प्रख्यापितवान् यदयं निर्णयः अकस्मान्नैव स्वीकृतः, अपितु सर्वकारेण एषः पदक्षेपः सम्यग् विचिन्त्य सन्धारितः। तेन विज्ञापितं यत् राष्ट्रियजनगणना मूलतः 21,200तमवर्षाय निर्धारिता आसीत्, परञ्च राजनीतिकप्रकरणसमित्या इदानीम् आगामी जनगणनायां जातिजनगणना सम्मेलितुं सैद्धान्तिकनिर्णयः स्वीकृतः। तेन प्रोक्तं यत् गृहमन्त्रिणा एकवर्षात् पूर्वमेव विषयेऽस्मिन् संकेतितम् आसीत्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रातः दक्षिणकोरियादेशस्य स्वीयसमकक्षेण चो ताए-युल इत्यमुना सह दूरभाषमाध्यमेन पहलगामे दुरापन्नस्य आतङ्कवादप्रकरणस्य विषये चर्चां साधितवान्। सामाजिकान्तर्जालिकसन्देशे डॉक्टर जयशंकरेण आतङ्कवादस्य अपाकरणार्थं विशेषबलं प्रदत्तम्। तेन पहलगामे दुरापन्ने आतङ्कवादप्रकरणे कोरिया गणराज्यस्य समर्थनाय श्री चो ताए-युल इत्यस्मै आभारभारं प्रकटीकृतम्। आईपीएल क्रिकेट क्रीडाद्वन्द्वे अद्य सायं जयपुरस्य सवाई मानसिंह क्रिकेट क्रीडाङ्गणे राजस्थान रॉयल्स दलं मुम्बई इंडियंस दलं सम्मुखीकरिष्यति। इयं स्पर्धा भारतीय समयानुसारं सायं 7:30 समारप्स्यते इति वार्ताः।